सन्निभम् लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् मौञ्जी कृष्णाजिनधरं नागयज्ञोपवीतनम् తాకట్లో ఉన్న మీ బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకి కొంటాం. శర్మ గోల్డ్ కంపెనీ. బాలేందు శకలం మౌళౌ వందేహం గణనాయకం చిత్రరత్నా విచిత్రాంగం చిత్రమాలా విభూషితం कामरूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नरा गन्धर्व सिद्धिविद्याधरे सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् अम्बिका हृदयानन्दं मातृभिः परिवेष्टितम् भक्तप्रियं मधोन्मन्तं वन्देऽहं गणनायकम् सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितम् सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणेशाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत् एकदन्तं महाकायं तप्तकाञ्चनसन्निभम् लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् मौञ्जी कृष्णाजिनधरं नागयज्ञोपवीतनम् बालेन्दु सकलं मौलौ वन्देऽहं गणनायकम् चित्ररत्ना विचित्रांगं चित्रमाला विभूषितम् कामरूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम्
मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नर गन्धर्व सिद्धिविद्याधरे सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् अम्बिका हृदयानन्दं मातृभिः परिवेष्टितम् भक्तप्रियं मधोन्मन्तं वन्देऽहं गणनायकम् सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितम् सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणेशाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत् एकदन्तं महाकायं तप्तकाञ्चनसन्निभम् लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतनम् बालेन्दुशकलं मौलौ वन्देऽहं गणनायकम् चित्ररत्ना विचित्राङ्गं चित्रमाला विभूषितम् कामरूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितम् पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नर गन्धर्व सिद्धिविद्याधरे सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् अम्बिका हृदयानन्दं मातृभिः परिवेष्टितम् भक्तप्रियं मधोन्मन्तं वन्देऽहं गणनायकम् सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितम् सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम्
गणेशाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभम् लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतनम् बालेन्दुशकलं मौलौ वन्देऽहं गणनायकम्। चित्ररत्ना विचित्राङ्गं चित्रमाला विभूषितम् कामरूपधरं देवं वन्देऽहं गणनायकम्। गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितम् पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम्। मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम्। यक्षकिन्नरा गन्धर्वा सिद्धिविद्याधरे सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम्। अम्बिका हृदयानन्दं मातृभिः परिवेष्टितम् भक्तप्रियं मधोन्मन्तं वन्देऽहं गणनायकम्। सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितम् सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम्। गणेशाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभम् लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतनम् बालेन्दुशकलं मौलौ वन्देऽहं गणनायकम्। चित्ररत्ना विचित्राङ्गं चित्रमाला विभूषितम् कामरूपधरं देवं वन्देऽहं गणनायकम्।
गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नरा गन्धर्वा सिद्धिविद्याधरे सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् अम्बिका हृदयानन्दं मातृभिः परिवेष्टितम् भक्तप्रियं मधोन्मन्तं वन्देऽहं गणनायकम् सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितम् सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणेशाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत् एकदन्तं महाकायं तप्तकाञ्चनसन्निभम् लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतनम् बालेन्दुशकलं मौलौ वन्देऽहं गणनायकम् चित्ररत्ना विचित्राङ्गं चित्रमाला विभूषितम् कामरूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नरा गन्धर्वा सिद्धिविद्याधरे सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् अम्बिका हृदयानन्दं मातृभिः परिवेष्टितम् भक्तप्रियं मधोन्मन्तं वन्देऽहं गणनायकम्
देवं सर्वविघ्नविवर्जितम् सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणेशाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभम् लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतनम् बालेन्दुशकलं मौलौ वन्देऽहं गणनायकम् चित्ररत्ना विचित्राङ्गं चित्रमाला विभूषितम् कामरूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितम् पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नरा गन्धर्वा सिद्धिविद्याधरे सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् अम्बिका हृदयानन्दं मातृभिः परिवेष्टितम् भक्तप्रियं मधोन्मन्तं वन्देऽहं गणनायकम् सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितम् सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणेशाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभम् लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतनम् बालेन्दुशकलं मौलौ वन्देऽहं गणनायकम्
रत्ना विचित्रांगं चित्रमाला विभूषितं कामरूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषकोत्तममारुह्य देवासुरमहाहवे कामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नरा गन्धर्वा सिद्धिविद्याधरे सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् अंबिका हृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मधोन्मन्तं वन्देऽहं गणनायकम् सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितम् सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणेशाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्